प्रिय भक्तों, जय श्री गणेश। आज भगवान श्री गणेश जी की कृपा से आपकी हर मनोकामना पूर्ण होने वाली है। यदि आपके घर में दुख और संकट हैं तो चिंता छोड़ दें। हम आपको एक शक्तिशाली मंत्र प्रस्तुत कर रहे हैं जिसे सुनते ही धन की वर्षा होगी। बस 11 मिनट लगाइए और फिर अनुभव कीजिए धन्य रात की संभावनाएं। अथाह धन की प्राप्ति होगी। और अब हमारे इस चैनल को सब्सक्राइब करके कमेंट में जय श्री गणेश भगवान लिखकर पूरे सच्चे मन से सुनना शुरू करते हैं। अस्य श्री पार्वती नंदनाय विघ्नराजा सिद्धिदायकं सर्वलोक देवाय श्री गणेशाय धनं देहि च नमस्कृतम्। अस्य श्री पार्वती नंदनाय विघ्नराजा सिद्धिदायकं सर्वलोक देवाय श्री गणेशाय धनं देहि च नमस्कृतम्। अस्य श्री पार्वती नंदनाय विघ्नराजा सिद्धिदायकं सर्वलोक देवाय श्री गणेशाय धनं देहि च नमस्कृतम्। अस्य श्री पार्वती नंदनाय विघ्नराजा सिद्धिदायकं सर्वलोक देवाय श्री गणेशाय धनं देहि च नमस्कृतम्। अस्य श्री पार्वती नंदनाय विघ्नराजा सिद्धिदायकं सर्वलोक देवाय श्री गणेशाय धनं देहि च नमस्कृतम्। अस्य श्री पार्वती नंदनाय विघ्नराजा सिद्धिदायकं सर्वलोक देवाय श्री गणेशाय धनं देहि च नमस्कृतम्। अस्य श्री पार्वती नंदनाय विघ्नराजा सिद्धिदायकं सर्वलोक देवाय श्री गणेशाय धनं देहि च नमस्कृतम्। अस्य श्री पार्वती नंदनाय विघ्नराजा सिद्धिदायकं सर्वलोक देवाय श्री गणेशाय धनं देहि च नमस्कृतम्। अस्य श्री पार्वती नंदनाय विघ्नराजा सिद्धिदायकं सर्वलोक देवाय श्री गणेशाय धनं देहि च नमस्कृतम्। अस्य श्री पार्वती नंदनाय विघ्नराजा सिद्धिदायकं सर्वलोक देवाय श्री गणेशाय धनं देहि च नमस्कृतम्। अस्य श्री पार्वती नंदनाय विघ्नराजा सिद्धिदायकं सर्वलोक देवाय श्री गणेशाय धनं देहि च नमस्कृतम्। अस्य श्री पार्वती नंदनाय विघ्नराजा सिद्धिदायकं सर्वलोक देवाय श्री गणेशाय धनं देहि च नमस्कृतम्। अस्य श्री पार्वती नंदनाय विघ्नराजा सिद्धिदायकं सर्वलोक देवाय श्री गणेशाय धनं देहि च नमस्कृतम्। अस्य श्री पार्वती नंदनाय विघ्नराजा सिद्धिदायकं सर्वलोक देवाय श्री गणेशाय धनं देहि च नमस्कृतम्। अस्य श्री पार्वती नंदनाय विघ्नराजा सिद्धिदायकं सर्वलोक देवाय श्री गणेशाय धनं देहि च नमस्कृतम्। अस्य श्री पार्वती नंदनाय विघ्नराजा सिद्धिदायकं सर्वलोक देवाय श्री गणेशाय धनं देहि च नमस्कृतम्। अस्य श्री पार्वती नंदनाय विघ्नराजा सिद्धिदायकं सर्वलोक देवाय श्री गणेशाय धनं देहि च नमस्कृतम्। अस्य श्री पार्वती नंदनाय विघ्नराजा सिद्धिदायकं सर्वलोक देवाय श्री गणेशाय धनं देहि च नमस्कृतम्। अस्य श्री पार्वती नंदनाय विघ्नराजा सिद्धिदायकं सर्वलोक देवाय श्री गणेशाय धनं देहि च नमस्कृतम्। अस्य श्री पार्वती नंदनाय विघ्नराजा
सिद्धिदायकं सर्वलोकदेवाय श्रीगणेशाय धनं देहि च नमस्कृतम्। अस्य श्रीपार्वतीनन्दनाय विघ्नराजा सिद्धिदायकम् सर्वलोकदेवाय श्रीगणेशाय धनं देहि च नमस्कृतम्। अस्य श्रीपार्वतीनन्दनाय विघ्नराजा सिद्धिदायकं सर्वलोकदेवाय श्रीगणेशाय धनं देहि च नमस्कृतम्। अस्य श्रीपार्वतीनन्दनाय विघ्नराजा सिद्धिदायकं सर्वलोकदेवाय श्रीगणेशाय धनं देहि च नमस्कृतम्। अस्य श्रीपार्वतीनन्दनाय विघ्नराजा सिद्धिदायकं सर्वलोकदेवाय श्रीगणेशाय धनं देहि च नमस्कृतम्। अस्य श्रीपार्वतीनन्दनाय विघ्नराजा सिद्धिदायकं सर्वलोकदेवाय श्रीगणेशाय धनं देहि च नमस्कृतम्। अस्य श्रीपार्वतीनन्दनाय विघ्नराजा सिद्धिदायकं सर्वलोकदेवाय श्रीगणेशाय धनं देहि च नमस्कृतम्। अस्य श्रीपार्वतीनन्दनाय विघ्नराजा सिद्धिदायकं सर्वलोकदेवाय श्रीगणेशाय धनं देहि च नमस्कृतम्। अस्य श्रीपार्वतीनन्दनाय विघ्नराजा सिद्धिदायकं सर्वलोकदेवाय श्रीगणेशाय धनं देहि च नमस्कृतम्। अस्य श्रीपार्वतीनन्दनाय विघ्नराजा सिद्धिदायकं सर्वलोकदेवाय श्रीगणेशाय धनं देहि च नमस्कृतम्। अस्य श्रीपार्वतीनन्दनाय विघ्नराजा सिद्धिदायकं सर्वलोकदेवाय श्रीगणेशाय धनं देहि च नमस्कृतम्। अस्य श्रीपार्वतीनन्दनाय विघ्नराजा सिद्धिदायकं सर्वलोकदेवाय श्रीगणेशाय धनं देहि च नमस्कृतम्। अस्य श्रीपार्वतीनन्दनाय विघ्नराजा सिद्धिदायकं सर्वलोकदेवाय श्रीगणेशाय धनं देहि च नमस्कृतम्। अस्य श्रीपार्वतीनन्दनाय विघ्नराजा सिद्धिदायकं सर्वलोकदेवाय श्रीगणेशाय धनं देहि च नमस्कृतम्। अस्य श्रीपार्वतीनन्दनाय विघ्नराजा सिद्धिदायकं सर्वलोकदेवाय श्रीगणेशाय धनं देहि च नमस्कृतम्। अस्य श्रीपार्वतीनन्दनाय विघ्नराजा सिद्धिदायकं सर्वलोकदेवाय श्रीगणेशाय धनं देहि च नमस्कृतम्। अस्य श्रीपार्वतीनन्दनाय विघ्नराजा सिद्धिदायकं सर्वलोकदेवाय श्रीगणेशाय धनं देहि च नमस्कृतम्। अस्य श्रीपार्वतीनन्दनाय विघ्नराजा सिद्धिदायकं सर्वलोकदेवाय श्रीगणेशाय धनं देहि च नमस्कृतम्। अस्य श्रीपार्वतीनन्दनाय विघ्नराजा सिद्धिदायकं सर्वलोकदेवाय श्रीगणेशाय धनं देहि च नमस्कृतम्। अस्य श्रीपार्वतीनन्दनाय विघ्नराजा सिद्धिदायकं सर्वलोकदेवाय श्रीगणेशाय धनं देहि च नमस्कृतम्। अस्य श्रीपार्वतीनन्दनाय विघ्नराजा सिद्धिदायकं सर्वलोकदेवाय श्रीगणेशाय धनं देहि च नमस्कृतम्। अस्य श्रीपार्वतीनन्दनाय विघ्नराजा सिद्धिदायकं सर्वलोकदेवाय श्रीगणेशाय धनं देहि च नमस्कृतम्। अस्य श्रीपार्वतीनन्दनाय विघ्नराजा सिद्धिदायकं
सर्वलोकदेवाय श्रीगणेशाय धनं देहि च नमस्कृतम्। अस्य श्रीपार्वतीनन्दनाय विघ्नराजा सिद्धिदायकं सर्वलोकदेवाय श्रीगणेशाय धनं देहि च नमस्कृतम्। अस्य श्रीपार्वतीनन्दनाय विघ्नराजा सिद्धिदायकं सर्वलोकदेवाय श्रीगणेशाय धनं देहि च नमस्कृतम्। अस्य श्रीपार्वतीनन्दनाय विघ्नराजा सिद्धिदायकं सर्वलोकदेवाय श्रीगणेशाय धनं देहि च नमस्कृतम्। अस्य श्रीपार्वतीनन्दनाय विघ्नराजा सिद्धिदायकं सर्वलोकदेवाय श्रीगणेशाय धनं देहि च नमस्कृतम्। अस्य श्रीपार्वतीनन्दनाय विघ्नराजा सिद्धिदायकं सर्वलोकदेवाय श्रीगणेशाय धनं देहि च नमस्कृतम्। अस्य श्रीपार्वतीनन्दनाय विघ्नराजा सिद्धिदायकं सर्वलोकदेवाय श्रीगणेशाय धनं देहि च नमस्कृतम्। अस्य श्रीपार्वतीनन्दनाय विघ्नराजा सिद्धिदायकं सर्वलोकदेवाय श्रीगणेशाय धनं देहि च नमस्कृतम्। अस्य श्रीपार्वतीनन्दनाय विघ्नराजा सिद्धिदायकं सर्वलोकदेवाय श्रीगणेशाय धनं देहि च नमस्कृतम्। अस्य श्रीपार्वतीनन्दनाय विघ्नराजा सिद्धिदायकं सर्वलोकदेवाय श्रीगणेशाय धनं देहि च नमस्कृतम्। अस्य श्रीपार्वतीनन्दनाय विघ्नराजा सिद्धिदायकं सर्वलोकदेवाय श्रीगणेशाय धनं देहि च नमस्कृतम्। अस्य श्रीपार्वतीनन्दनाय विघ्नराजा सिद्धिदायकं सर्वलोकदेवाय श्रीगणेशाय धनं देहि च नमस्कृतम्। अस्य श्रीपार्वतीनन्दनाय विघ्नराजा सिद्धिदायकं सर्वलोकदेवाय श्रीगणेशाय धनं देहि च नमस्कृतम्। अस्य श्रीपार्वतीनन्दनाय विघ्नराजा सिद्धिदायकं सर्वलोकदेवाय श्रीगणेशाय धनं देहि च नमस्कृतम्। अस्य श्रीपार्वतीनन्दनाय विघ्नराजा सिद्धिदायकं सर्वलोकदेवाय श्रीगणेशाय धनं देहि च नमस्कृतम्। अस्य श्रीपार्वतीनन्दनाय विघ्नराजा सिद्धिदायकं सर्वलोकदेवाय श्रीगणेशाय धनं देहि च नमस्कृतम्। अस्य श्रीपार्वतीनन्दनाय विघ्नराजा सिद्धिदायकं सर्वलोकदेवाय श्रीगणेशाय धनं देहि च नमस्कृतम्। अस्य श्रीपार्वतीनन्दनाय विघ्नराजा सिद्धिदायकं सर्वलोकदेवाय श्रीगणेशाय धनं देहि च नमस्कृतम्। अस्य श्रीपार्वतीनन्दनाय विघ्नराजा सिद्धिदायकं सर्वलोकदेवाय श्रीगणेशाय धनं देहि च नमस्कृतम्। अस्य श्रीपार्वतीनन्दनाय विघ्नराजा सिद्धिदायकं सर्वलोकदेवाय श्रीगणेशाय धनं देहि च नमस्कृतम्। अस्य श्रीपार्वतीनन्दनाय विघ्नराजा सिद्धिदायकं सर्वलोकदेवाय श्रीगणेशाय धनं देहि च नमस्कृतम्। अस्य श्रीपार्वतीनन्दनाय विघ्नराजा सिद्धिदायकं
सर्वलोकदेवाय श्रीगणेशाय धनं देहि च नमस्कृतम्। अस्य श्रीपार्वतीनन्दनाय विघ्नराजा सिद्धिदायकं सर्वलोकदेवाय श्रीगणेशाय धनं देहि च नमस्कृतम्। अस्य श्रीपार्वतीनन्दनाय विघ्नराजा सिद्धिदायकं सर्वलोकदेवाय श्रीगणेशाय धनं देहि च नमस्कृतम्। अस्य श्रीपार्वतीनन्दनाय विघ्नराजा सिद्धिदायकं सर्वलोकदेवाय श्रीगणेशाय धनं देहि च नमस्कृतम्। अस्य श्रीपार्वतीनन्दनाय विघ्नराजा सिद्धिदायकं सर्वलोकदेवाय श्रीगणेशाय धनं देहि च नमस्कृतम्। अस्य श्रीपार्वतीनन्दनाय विघ्नराजा सिद्धिदायकं सर्वलोकदेवाय श्रीगणेशाय धनं देहि च नमस्कृतम्। अस्य श्रीपार्वतीनन्दनाय विघ्नराजा सिद्धिदायकं सर्वलोकदेवाय श्रीगणेशाय धनं देहि च नमस्कृतम्। अस्य श्रीपार्वतीनन्दनाय विघ्नराजा सिद्धिदायकं सर्वलोकदेवाय श्रीगणेशाय धनं देहि च नमस्कृतम्। अस्य श्रीपार्वतीनन्दनाय विघ्नराजा सिद्धिदायकं सर्वलोकदेवाय श्रीगणेशाय धनं देहि च नमस्कृतम्। अस्य श्रीपार्वतीनन्दनाय विघ्नराजा सिद्धिदायकं सर्वलोकदेवाय श्रीगणेशाय धनं देहि च नमस्कृतम्। अस्य श्रीपार्वतीनन्दनाय विघ्नराजा सिद्धिदायकं सर्वलोकदेवाय श्रीगणेशाय धनं देहि च नमस्कृतम्। अस्य श्रीपार्वतीनन्दनाय विघ्नराजा सिद्धिदायकं सर्वलोकदेवाय श्रीगणेशाय धनं देहि च नमस्कृतम्। अस्य श्रीपार्वतीनन्दनाय विघ्नराजा सिद्धिदायकं सर्वलोकदेवाय श्रीगणेशाय धनं देहि च नमस्कृतम्। अस्य श्रीपार्वतीनन्दनाय विघ्नराजा सिद्धिदायकं सर्वलोकदेवाय श्रीगणेशाय धनं देहि च नमस्कृतम्। अस्य श्रीपार्वतीनन्दनाय विघ्नराजा सिद्धिदायकं सर्वलोकदेवाय श्रीगणेशाय धनं देहि च नमस्कृतम्। अस्य श्रीपार्वतीनन्दनाय विघ्नराजा सिद्धिदायकं सर्वलोकदेवाय श्रीगणेशाय धनं देहि च नमस्कृतम्। अस्य श्रीपार्वतीनन्दनाय विघ्नराजा सिद्धिदायकं सर्वलोकदेवाय श्रीगणेशाय धनं देहि च नमस्कृतम्। अस्य श्रीपार्वतीनन्दनाय विघ्नराजा सिद्धिदायकं सर्वलोकदेवाय श्रीगणेशाय धनं देहि च नमस्कृतम्। अस्य श्रीपार्वतीनन्दनाय विघ्नराजा सिद्धिदायकं सर्वलोकदेवाय श्रीगणेशाय धनं देहि च नमस्कृतम्। अस्य श्रीपार्वतीनन्दनाय विघ्नराजा सिद्धिदायकं सर्वलोकदेवाय श्रीगणेशाय धनं देहि च नमस्कृतम्।